ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे स्वतःसिद्धं शुद्धस्फटिकमणिभूभृत्पतिपठं सुधासध्रीचिभ्युर्दिति भिरवदात त्रिभुवनम् अनन्तरस्तैयं तैरनुविहित हेषा हलहलं हतशेषावज्यं हयवदीनमीडिमहीमहः समाहारः साम्ना प्रतिपदमरुचां धामयुजुषां लयः प्रचूहानां लहरि वितितर्भोतजलधेः कधा दर्पक्षुभ्यत्कथककुलकोलाहलभवम् हरन् त्वं हयवदन हयवदनहेशाहलहलः प्राचीनसन्ध्यकाचिदन्नर्निशायाः प्रज्ञदृष्टेर्ज्ञानश्रीपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागी मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणानबद्धदीक्षम् दयानिधिं देहभृतां शरण्यम् देवं अयग्रीवमहं प्रपद्ये अपौरुषैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारम् स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरीशस्यमूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन्नियन्तम् विदिच्य वाचाम् निधवच्चितभागधेयः दै चापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत् वितर्कडोलां वितर्कडोलाम् व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वम् तेनैव देव त्रिदशे स्वराणाम् असृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्त तन्तोः शरीरम् अखण्डसैन्यैः विषाम् प्रदानैः आप्यायनं योम सदाम् विदत्स्ये यन्मूलमिदकृतिभाति तत्त्वम् यन्मूलमाम्नाय महाद्रुमाणाम् तत्त्वेन जानन्ति विशुद्धसत्त्वाः अव्याकृताद्वाकृतवानसित्वं नामानि रूपाणि च यानि पूर्वम् संशन्ति तेषां चरमां प्रतिष्ठां वागीसर त्वां त्वदुपज्ञवाचः तवानन्दसुधा प्रसूतिम् विपचितश्चेतसि भावयन्तो वेलामुदारामि वा दुग्धसिन्धोः मनोगतम् पश्यति यः सदात्वा मनीषिणाम् मानस राजहंसं स्वयम् कुरो भावविवादभाजाः किङ्कुर्वत्वेतस्य गिरो यदार्हम् अपि क्षणार्थं कलयन्ति ये त्वामाप्लवयन्तं विशदैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवधान्यसुधाभिषेकात् वहन्ति धान्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अन्वेषि वानान्ध्रुमन्यम् स्वामिन् प्रती च हृदयेन धन्याः त्वद्वान्त चन्द्रोदय वर्धमानम् पयोभिरक्षाम् पयो परिवाहयन्ति स्वैरानुभावाः त्वदीधीनभावाः समृद्धिवीर्यास्त्वदनुग्रहेण विपश्चितो नाधत्तरन्ति मायाम् वैहारिकीं मोहनपिञ्जगान्ते प्राग्निर्मितानाम् तपसां विपाकात् प्रत्यग्रनिःसेयसम्पदो मे समेधिशीरं क्षीरंस्तव पादपद्मे सङ्कल्प चिन्तामणैः प्रणामाः विलुप्तमूर्धन्य लिपि पदङ्ग्रिराजीवरजः कणानाम् भूयात् प्रसादो मयिनाथ भूयात् परिस्फुरन् नू पुरचित्रभानु प्रकाशनिर्धूतमोऽनुषङ्गाम् पदद्वयिं ते परिचिन्महेन्तः प्रभोदराजीवविभातसन्ध्याम् तत्किञ्जरालज्ञरणोच्वितानाम् त्वयैव कल्पान्तरपालितानाम् मञ्जुप्रणादां मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः सन्निन्तयामि प्रतिभादशास्तान् सन्दुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभां व्याख्यानमुद्रा मधुरम् करन्ति चित्ते करोमि स्फुरिताक्षमालम् सव्येतरं नाथकरं त्वदीयम् ज्ञानामृतो दक्षिणलालसानाम् लीलाघटीयन्तमिवा श्रितानाम् प्रभोदसिन्धोररुणैः प्रकाशैः प्रवालसञ्ज्ञातमिवोद्वहन्तम् विभावये देव स वामाकरं दक्षिणमाश्रितानां तमांसि भित्त्वा विशिधैर्मयूखैः संव्रीणयन्तं विदुषश्चकोरान् निशमाये त्वाम् नवपुण्डरीके शरङ्गने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीया दयातरङ्गानुचारः कटाक्षाः श्रोत्रेषु पुंसामृतम् क्षरन्तीम् सरस्वतीं संसृतकामधेनुम् विशेषविद्वारशदेषु नाधा विदग्धगोष्ठीसमञ्ज्ञराणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनेमभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वाम् अदृणन् शब्दमयेन धाम्ना स्वामिन्माजेषु समीधिशीया स्वच्छन्दवादावहबद्धसूरः नानाविधानमगतिः कलानाम् न चापि तीर्थेषु कृतावतारः ध्रुवन्तवानाधपरिग्रहायाः नवं नवं पात्रमिदं दयाः अकम्पनीयन्यपनीतिभेदैरलं कृषीरं हृदयं मदीयम् शङ्काकलन्यावगमोज्ज्वलानि तत्त्वानि संयञ्चितव प्रसादात् व्याख्यामुद्राम् करसि रसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषिण्णः अम्लान सुभिः प्लावयुन्माम् माम् आविर्भूया धनगमहिमा मानसे वागधीशः वागर्धसिद्धिहितोः पटत हयग्रीवसंस्थितिं भक्त्या कवितार्किकेसरिणा वेङ्कटनाथेन विरचिता मेता इति कवितार्कसिंहस्य सर्वतन्त्र स्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीहयग्रीवस्तोत्रं सम्पूर्णः